सर्वेभ्यो नमो नमः। आज मैं लघु सिद्धांत कौमुदी के ऋण्यंत प्रक्रिया से लेकर के लकारार्थ प्रक्रिया तक सुनाने जा रहा हूँ। श्री गणेशाय नमः। अथ ऋण्यंत प्रक्रिया। स्वतंत्रः कर्ता क्रियायां स्वातंत्र्येण विवक्षितोऽर्थः कर्ता स्यात्। तत्प्रयोजको हेतुश्च कर्तुः प्रयोजको हेतुसंज्ञः कर्तृसंज्ञश्च स्यात्। हेतुमति च प्रयोजक व्यापारे प्रेषणादौ वाच्ये धातोर्णित् स्यात्। भवन्तं प्रेरयति भावयति। ओह पुयर्ज्य परे शनि परे यदंगम तदवयवाभ्यासो कारस्य इति स्यात्। पवर्ग यर्जकारेषु वर्ण परेषु परतः अर्ति ह्री ब्ली री क्नुईक्ष्माय्यातां पुंगडौ स्थापयति। तिष्ठतेरित् उब्धाया इदादेशः स्यात् चङ्परेणौ अतिष्ठिपत्। घटचेष्टायां मितां ह्रस्वा घटादीनां ज्ञपादीनां चोपधाया ह्रस्वा घटयति। ज्ञप ज्ञाने ज्ञापने च ज्ञपयति अजिज्ञपत् इति ऋण्यंत प्रक्रिया। अथ सन्नन्त प्रक्रिया। धातोः कर्मणः समानकर्तृकादिच्छायां वा इसी कर्मण इसड़ई कर्तृकात् धातोः सन्प्रत्ययो वा स्यादिच्छायां पठव्यक्तायां वाचि। सन्यंगो सन्नन्तस्य यगन्तश्च धातुरनभ्यासः प्रथमस्यैकाचो द्वेष्टो जादेस्तु द्वितीयस्य। सन्नितः पठितुम् इच्छति पिपठिसति। कर्मणः किं गमनेन्नेच्छति। समानकर्तृकात् किं शिष्याः पठन्त्विति इच्छति गुरुः। वाग्ग्रहणाद् वा किमपि। लुङ् सनोर्घस्री सह स्याद् धातुके सस्यतः स्यात् स्यादावार् धातुके। अत्तुम् इच्छति जिघत्सति एकाच इति नेट्। अज्झनगमां सनि अजन्तानां हन्तेर्जादेश गमेश्च दीर्घो झलादौ सनि। इको झलिगन्तात् झलादि संकृत स्यात्रीति धातोः। कर्तुम् इच्छति चिकीर्षति। सन्निग्रह घोष ग्रहेर्गुहेर्गन्ताच्च सन इड्ना स्यात् बुभूषति इति सन्नन्त प्रक्रिया। अथ यगन्त प्रक्रिया। धातोरेकाचो हलादेः क्रिया समभिहारेयं। पौनः पुण्ये भिषार्थे च द्योत्ये धातोरेकाचो हलादेर्यं स्यात्। गुणो यं लुको अभ्यासस्। गुणो यं लुके च परता गिदन्तत्वादात्मनेपदं। पुनः पुनरतिशयेन वा भवति। वो भूयते वो भूयाञ्चक्रिया वो भूयिष्ठ। नित्यं कौटिल्ये गतौ गत्यर्थात् कौटिल्य एव यं न स्यात् क्रिया समभिहारे। यं स्यात् न तो क्रिया समभिहारे। दीर्घो कितः कितोऽभ्यासः। दीर्घो यं लिखो कुटिलं व्रजति वा व्रजते। यस्य हलः यस्येति संघातक ग्रहणं। हलः परस या शब्दस्य लोप आद धातुके आदेः परस अतो लोपः। वा व्रजाञ्चक्रे वा व्रजिता। ऋदुपधस्य धातुरभ्यासस्य ऋगागमो यं लुको। वरि व्रजते वरि व्रताञ्चक्रे वरि वर्तिता। क्षुभनादिसुचारत्वं न नरि नृत्यते जरि गृह्यते इति यगन्त प्रक्रिया। अथ यंगलुक प्रक्रिया। यंगोच या यंगोचि प्रत्यये लुक् स्यात् चकारात्मं विनापि क्वचित्। अनैमित्तिकोयमन्तरङ्गत्वादादौ भवति। ततः प्रत्ययलक्षणे ण्यगन्तत्वाद्वित्वम्। अभ्यासकार्यं धातुत्वा लडादयः गोपायति। शेषात् कर्तरि परस्मैपदं चरकरीतं चेत्यदादौ पाठाच्छपो लुक्। यंगो वा यंगलुङन्तात् परसरादेः पितसार धातुकस्येड् वा स्यात्। भूस्वोरिति गुणनिषेधो। यंगलुकी भाषायां न वो भूति ते तिक्ते छन्दसि निपातनात्। वो भवीति वो भूति वो भूतः अदभ्यस्तात्। वो भुवति वो भुवान् चकार वो भुवामास। वो भविता वो भविष्यति वो भवीत वो भूत वो भूतात् वो भूतां वो भुवत् वो भूय वो भवानि अबो भवित अबो भूत अबो भूतां अबो भू अबो भविष्यत् इति यंगलुक प्रक्रिया। अथ नाम धातुः शुभ आत्मनः कच्। इसी कर्मण एष तु संबंधिनः सुबन्तादिच्छायामर्थे कच् प्रत्ययो वा स्यात्। सुपो धातु प्रातिपदिकयोः एतयोरवयवस्य सुपो लुक्। क्यच च अवर्णस्य इह आत्मनः पुत्रमिच्छति पुत्री यतिनः। क्यचिकङ्किच नान्तमेव नान्यत् न लोपः। राजी यतिनान्तमेवेति किं वाच्यति। हलि च गीर्यति पूर्यति धातोरित्यो नेह दिवमिच्छति दिव्यति। क्यस्य विभाषा हलः परिहो क्यचिकङ्गोर्लोपो वार् धातुके आदेः परस्य अतो लोपः। तस्य स्थानित्वाल्लघुपदगुणो न सम्मिधिता काम्यच्च। उक्तविषये काम्यच्च स्यात्। पुत्रमात्मनिच्छति पुत्रकाम्यते पुत्रकामिता। उपमानादाचार्य उपमानात् कर्मणः सुबन्तादाचार्यर्थे क्यच। पुत्रमिवाचरति पुत्रीयति छात्रं। विष्णुयति द्विजं स्वा इवाचरति। सर्वप्रातिपदिकेभ्यः क्विवा वक्तव्यः। अतो गुणे कृष्ण इवाचरति कृष्णति स्वा इवाचरति स्वति सस्वौ।
अनुनासिकस्य कोई झलो किंक्ति अनुनासिकान्तस्योपधाया दीर्घा स्यात् क्व झलादुज किंक्ति इदमिवाचर इदामतिराजेव राजानति पंथा इव पथीनति कष्टाय क्रमणे चतुर्थन्तात् कष्टशब्दादुत्साहेऽर्थे क्यांग स्यात् कष्टाय क्रमते कष्टायते पापं कर्तुमुत्साहः इत्यर्थः शब्दवैरकलह भ्रकणो मेघेभ्यः करणे एभ्यः कर्मभ्यः करोत्यर्थे क्यांग स्यात् शब्दं करोति शब्दायते तत् करोति तदा चष्टे इति ऋच् प्रातिपदिकाधात्वर्थे बहुलमिष्ठवच्च प्रातिपदिकाधात्वर्थे ऋच् स्यात् इष्ठे यथा प्रातिपदिकस्य पुम्मद्भावरभावटिलो विन्मतुब्लो यडादिलो प्रस्थस्फाद्यादेः संज्ञास्तद्वर्णावपि स्युः इत्यल्लोपाघटं करोत्या चष्टे वा घटयति इति नाम धातवः। अथ कण्डवादयः कण्डवादिभ्यो एभ्यो धातुभ्यो नित्यं यत् स्यात् स्वार्थे कण्डूय गात्र विघर्षणे कण्डूयति कण्डूयत इत्यादि इति कण्डवादयः। अथ आत्मनेपद प्रक्रिया कर्तरि कर्म व्यतिहारे क्रिया विनिमये द्योत्य कर्तर्यात्मनेपदं व्यतिलुनीते अन्यस्य योग्यं लवनं करोति इत्यर्थः। निर्विश न गतिहीनसार्थेभ्यः व्यतिगच्छन्ति व्यतिघ्नन्ति निर्विशः निविशिते परिव्यवेभ्यः क्रिया परिक्रीडिते विक्रीडिते अवक्रीडिते विपराभ्यां जे विजयते पराजयते समौ प्रविभ्यः संतिष्ठिते अवतिष्ठिते प्रतिष्ठिते वितिष्ठिते अपहनवैज्ञः सत्वजानीति अपरपतीत्यर्थः। अकर्मकाच्च सर्पिषो जानीते सर्पिषो पायेन प्रवर्तते इत्यर्थः। उदस्थः सकर्मकात् धर्ममुच्चरते उल्लङ्घ्य गच्छति इत्यर्थः। समस्तृतीयायुक्तात् अर्थेन संचरते दाढश्च साच्येत् चतुर्थर्थे सम्पूर्वाद्यार्थ तृतीयान्ते नियुक्तादुक्तं स्यात् तृतीया चेत् चतुर्थ्यर्थे दास्या संयच्छते कामी पूर्ववत् सना पूर्वयो धातुस्तेन तुल्यं सन्नन्तादप्यात्मनेपदं स्यात् इति दिशते। हलन्ताच्च एक समीपात् धलः पुरोझलादि संकीर्त्य निविवक्षिते गन्धनावक्षेपण सेवन साहसिक प्रतियत्न प्रकथनोपयोगेषु क्रिया गन्धनं सूचनम् उत्कुरुते सूचयतीत्यर्थः। वक्षेपणं भर्सनं सेनोवटिकाम् उत्कुरुते भर्सयतीत्यर्थः। हरिमुपकुरुते सेवते इत्यर्थः। परदारान् प्रकुरुते तेषु सहसा प्रवर्तते गुणमाधत्ते कथा प्रकृते प्रकथयति इत्यर्थः। शतं प्रकृते धर्मार्थं विनियुङ्क्ते एषु किं कटं करोति भुजो नवने ओदरं भुङ्क्ते नवने किं महीं भुनक्ति इत्यात्मनेपद प्रक्रिया। अथ परस्मैपद प्रक्रिया अनुपराभ्यां क्रिया कर्तृके च फले गन्धनादौ च परस्मैपदं स्यात् अनुकरोति पराकरोति अभिप्रत्यतिभ्यः क्षिपच्छिप प्रेडे स्वरितेत् अभिक्षिपति प्राद्वः प्रवहति परेभ्यः परिमिष्यति व्यांगपरिभ्यो रमारम क्रीडायां विरमति उपाच्य यज्ञदत् उपरमति उपरमयति इत्यर्थः। उल्लङ्घ्य अन्तर्भावितरेर्थोऽयम् इति परस्मैपद प्रक्रिया इति पदव्यवस्था। अथ भावकर्म प्रक्रिया भावकर्मणो लस्यात्मनेपदं सार्वधातुके धातुर्यग् भावकर्मवाचिनि सार्वधातुके भावः क्रिया सा च भावात् कलकारेणानुद्यते। इसमें तस्मद्भ्यां सामानाधिकरण्या भावात् प्रथमा पुरुषः तिङ्वाचिक क्रियया अत्र विरूपत्वेन द्वित्वाद्य प्रतीतेन द्विवचनादि किं त्वेकवचनमेवोत्सर्गतः त्वया मया अन्यैश्च भूयते बहुवे स्यासच सीयुक्तासेषु भावकर्मणो रूपदेशे जनग्रहदृशां चिडवदृच्च उपदेशे यो अच तदन्तानां हनादीनां च चिडिवाङ्कारं वा स्यात् स्यादिषु भावकर्मणोर्गम्यमानयो स्यादीनाम् इडागमस्य। चिडवद भाव पक्षे में चिडवद भावावृत्ति भाविता भविता भाविशिष्ट भाविता भविता भाविष्यते भाविष्यते भाव्यत भाव्यत भाविशिष्ट भाविशिष्ट भाविशिष्ट। चिड़ भावकर्मणो चिड़ शब्द भावकर्मवाचिनी जा शब्द पर अभावी भाविष्यत अभविष्यत। अकर्मकोऽप्युपसर्गवत् सकर्मकः अनुभूयते आनन्दश्चैत्रे त्वया मया च अनुभूयते अनुभूयन्ते त्वमनुभूयसे अहमनुभूये अनुभावि अनुभाविषताम् अनुभविष्यतां मृडिलोपः भाव्यते भाव्याञ्चक्रे भाव्यां भूवे भाव्यामासे। चिडवदिट् आभीयत्वेन सिद्धत्वाडिलोपः भाविता भाविता भाविष्यते भाविष्यते भाव्यत भाव्यत भाविशिष्ट भाविशिष्ट भाव्य भाविषताम् अभाविषतां। बुभूषिते बुभूषाञ्चक्रे बुभूषिते बुभूषाञ्चक्रे बुभूषिता बुभूषिते बोभूयते बोभूयते अक्र सावधातुकयोर् दीर्घस्तूयते विष्णुस्ताविता स्तोतास्ताविस्ताविषातां स्तोतां। रीगतौ गुणोतीति गुणा आर्यते श्रे स्मरणे स्मरते सस्मरे उद्देश्य ग्रहणात् चिडवदिट् आर्यता अर्थे स्मरते स्मरता अन्दितामिति न लोपः सरसते इदितस्तु नन्दते संप्रसारणम् इज्यते। तनोते यकि आकारवन्त देशो वासातायते तनते तपोनुतापे च तपश्चेष्टिना कर्म कर्तर्यनुतापे चानुतप्तपापन घुमास्थेति त्वं दीयते धीयते ददे। आतो युक् चिड़कितो आदन्तानां युगागमस्याच्चिडीडि तिकृति च अजन अजनिष दीपि दीप्तो दीप्यते दीप दायिता दाता दासिष दायसिष अदाय दायशता अदाय अदायशता
अदायिषातां भज्यते भञ्ज्येश्चिचिडि न लोपो वा स्यात् अभाज्यभञ्ज लभ्यते विभाषाश्चिड्मूलो लभिर्नमागमो वा स्यात् अलम्भ्यलाभि इति भावकर्म प्रक्रिया। अथ कर्मकर्तृप्रक्रिया। यदा कर्मैव कर्तृत्वेन विवक्षितं तदा सकर्मकाणामपकर्मकत्वात् कर्तृभावे च अलकारः। कर्मवत् कर्मणा तुल्यक्रिया कर्मस्थया क्रिया तुल्यक्रिया कर्ता कर्मवत् स्यात्। तेन यगात्मनेपद चिड़चिड़वदिटः स्युः पच्यते फलं भिद्यते काष्ठम् अपाच्य भेदभावे भिद्यते काष्ठेन इति कर्मकर्तृप्रक्रिया। अथ लकारार्थ प्रक्रिया। अभिज्ञावचने लिट् स्मृतिबोधिन्युपपदे भूतानद्यतनेर्थे धातो लिट् वसनिवासे स्मरस कृष्ण गोकुले वत्स्यामा एवं बुद्धिसे चेतेसे इत्यादि प्रयोगेपि। न यदि योगे उक्तं न अभिजानाश कृष्ण यद्वने अभुञ्जमहि। लट्स में लिटोपवादः यजति स्म युधिष्ठिरः वर्तमान सामीप्य वर्तमान वद्व वर्तमान ये प्रत्यया उक्तास्ते वर्तमान सामीप्य भूते भविष्यति च वा स्युः। कदा गतो से अमा गच्छामि अमागमं वा कदा गमिष्यसे एषा गच्छामि एषा गमिष्यामि वा। हेतुमतो लिङ् वा स्यात् कृष्णं नमेच्चे सुखं यायात् कृष्णं नंसच्चे सुखं यास्यति भविष्यत्ये वेशते ने हन्तीति पलायते विधि निमन्त्रणेत लिङ् विधि प्रेरणं भृत्यादर निकृष्टस्य प्रवर्तनं यजेत निमन्त्रणं नियोगकरणम् आवश्यक श्राद्ध भोजनादौ दौहित्रादेः प्रवर्तनम् इह भुञ्जीत आमन्त्रणं कामचारानुज्ञा इहासीत् तधिष्ठं सत्कारपूर्वको व्यापारः पुत्रमध्यापयेद् भवान् संप्रश्नः संप्रधारणं किं भो वेदमधीयि उत तर्कं प्रार्थनां याञ्च भो भोजनं लभे एवं लोट इति लकारार्थ प्रक्रिया इति दिगंतम समाप्तम। यदि आज के कंठस्थ पाठ में आपको कोई भी त्रुटि लगे तो कमेंट बॉक्स में कमेंट करें। राधे राधे।